श्री गुरुभ्यो नमः। दहर विद्या प्रकाशिका षट्सप्ततितमे पत्रे तत्रैव सप्तमे ये स्मरन्ति इत्यत्र आरम्भः करणीयः। एतच्च इदानीं उपासनस्य फलम् उच्यमानं वर्तते। उपासकाः उपासना फलभूतं कं लोकं प्राप्नुवन्ति इति विषयः इदानीम् आरभ्यते। ये स्मरन्ति सदा कालम् ईशानं पूजयन्ति वा रुद्रलोकात् परिभ्रष्टाः विज्ञेयास्ते गणेश्वराः। कालम् ईशानं सदा ये स्मरन्ति अथवा ये पूजयन्ति ते रुद्रलोकात् परिभ्रष्टाः इति अस्ति। रुद्रलोकात् परिभ्रंश सिद्ध्यर्थं प्रथमतः तेषां रुद्रलोकगमनम् आवश्यकम्। अतः एवं योजयितुं शक्यते इति भाति। रुद्रलोकं गत्वा तत्र ऐश्वर्यम् अनुभूय ततः परं ततः लोकान्तरं गताः रुद्रलोकात् परिभ्रष्टाः भवन्ति ते तत्र गणेश्वराः भवन्ति, कस्यचित् गणस्य ईश्वराः। इतः प्रागपि एतादृशश्लोकः आगतः, परन्तु रुद्रलोकात् परिभ्रष्टाः इति तु वाक्यं तत्र नास्ति। एककालं द्विकालं वा त्रिकालं वापि नित्यशः ये स्मरन्ति विरूपाक्षं विज्ञेयास्ते गणेश्वराः इति अस्ति। अनन्तरम् अस्तु एवं भवितुमर्हति इति भाति। अन्यथा रुद्रलोकात् परिभ्रष्टा इति कथनस्य विशिष्य कोऽपि अभिप्रायः नावगम्यते। स्मरणादेव रुद्रस्य पापसङ्घातपञ्जरं शतधा भेदमायाति गिरिः वज्रहतो यथा। किमपि समीचीनमस्ति। भगवतः रुद्रस्य स्मरणमेव सर्वस्यापि पापस्य विनाशकम्। एवञ्च तत्र उपमानं दीयते। गिरिः वज्रेण हतः गिरिः यथा शतधा भेदमायाति तथा पापसङ्घातपञ्जरमपि शतधा भेदमायाति। अस्य कोऽर्थः नश्यति इत्येवर्थः। तत्र भिन्नं भिन्नं शकलं भवति इति अर्थो नास्ति। तत्रैव एकादशे शिवार्चाग्निपरो नित्यं तद्भक्तानाञ्च भोजनं पर्वमैथुनवर्जः स्यात् श्रीमान् शिवगृहाश्रमी। देव अग्नि अतिथि भैक्षार्थं पचेत् नैव आत्मकारणा आत्मार्थं यः पचेन् मोहात् नरकाय स जीवति। एवञ्च शिवार्चापरस्य केचन नियमाः उच्यन्ते। शिवार्चाग्निपरः नित्यं शिवार्चापरः अग्निपरः इत्यपि भवितुमर्हति इति भाति। अथवा शैवदीक्षायुक्तानां कश्चन अग्निविशेषः उपास्यः अत्र विवक्षितः इत्यपि वक्तुं शक्यते इति भाति। एवं तद्भक्ता इदं नित्यं प्रतिदिनं शिवार्चाग्निपरत्वं तद्भक्तानाञ्च भोजनं। शिवभक्तानां भोजनं सम्पादनीयम्। पर्वमैथुनवर्जस्यात् श्रीमान् शिवगृहाश्रमी। देवान् अग्नि अतिथि भैक्षार्थ देवान् इति न देव अग्नि अतिथि भैक्षार्थं पचे। तद्गृहे पाकः यः भवति तेन पाकेन दैवं कर्म अग्निकर्म अतिथि भोजनञ्च भवति इति कृत्वा तत् पक्वम् अन्नम् एतदर्थं भवति। देवाग्नि अतिथि भैक्षार्थं एवमेव पाकः तस्य गृहे भवेत्। नैव आत्मकारणात् कदापि केवलं स्वस्य भोजनार्थं पाकः न भवेत्। यतः आत्मार्थं यः पचेत् मोहात् नरकाय स जीवति। तस्य विषये बहु निन्दा उपलभ्यते शास्त्रेषु। यः केवलम् आत्मार्थम् अन्नं पचति तस्य निन्दा बहुधा उपलभ्यते।
यः शिवब्रह्मचारी स्यात् सः शिवार्चाग्नितत्परः भवेत् जितेन्द्रियः शान्तः नैष्ठिको भौतिकोऽपि वा। इदानीं पूर्वं गृहाश्रमी इति गृहस्थविषये उक्तम्, इदानीं ब्रह्मचारी अपि शिवपूजा तत्परः कश्चन भवति चेत् तस्य विषये उच्यते यः शिवब्रह्मचारी स्यात्। पूर्वं शिवगृहाश्रमी उक्तः, इदानीं शिवब्रह्मचारी उच्यते। सः शिवार्चाग्नितत्परः भवेत्, भवेत् जितेन्द्रियः, जितेन्द्रियः भवेत्, शान्तः भवेत्, नैष्ठिकः। भौतिकः इति वर्तते, नैष्ठिकः इत्युक्ते आजन्म ब्रह्मचारी इत्यर्थो भवति। भौतिकोऽपि वा इत्युक्ते तु अहं चिन्तयामि एतत् समभिव्याहारात् उपकुर्वाणकः तस्मिन् काले ब्रह्मचारी भूतः भवेत्। यः सर्वसंग निर्मुक्तः कंदमूलफलाशनः शिववैखानसोज्ञेयः शिवार्चाग्निपरो भवेत्। पूर्वं गृहस्थः ब्रह्मचारी च उक्तः पूर्वयोः श्लोकयोः। अत्र तु वैखानसः इति वानप्रस्थः उच्यते। अतः सर्वसंगविनिर्मुक्तः भवेत्, कंदमूलफलाशनः एतदेव तस्य अशनं स्यात्। सः शिववैखानसः, शिववानप्रस्थः भवति, सोऽपि शिवार्चाग्निपरो भवेत्। निवृत्तः सर्वसंगेभ्यः शिवध्यानपरः सदा। अत्र शिवार्चाग्निपरः इति नास्ति, एवञ्च अग्निसेवनं सन्यासाश्रमे नास्ति इति कृत्वा तद्विशेषणम् अत्र न दृश्यते। शिवयतीन्द्रोऽयं ज्ञेयः शिवयतीन्द्रोऽयं भस्मनिष्ठो जितेन्द्रियः। सर्वसंगेभ्यः निवृत्तो भवेत्, शिवध्यानपरः भवेत्, भस्मनिष्ठः जितेन्द्रियश्च भवेत्, शिवसन्यासी। एतत् सर्वं कुत्र अस्ति? शिवधर्मे, शिवधर्मोत्तरपुराणवचनानि इमानि। आदित्यपुराणे त्रयस्त्रिंशाध्याये इन्द्रं प्रति बृहस्पतिः। तर्हि आदित्यपुराणेपि एतादृशः विषयः प्रस्तुतः अस्ति। अनन्तगुणावासः परानन्दैकविग्रहः ध्यातः कैवल्यदः पुंसां महादेवः न चापरः। सः महादेवः अस्ति। कथमस्ति? गुणावासः, अनन्तानां गुणानाम् आवासस्थानभूतः वर्तते, अनन्तगुणसम्पन्नः इत्यर्थः। एवञ्च परानन्दैकविग्रहः, परमानन्दस्वरूपो वर्तते। ध्यानमात्रेण कैवल्यप्रदः, पुंसां कैवल्यप्रदो भवति। ध्यातः कैवल्यदः पुंसां महादेवः। ईदृशः अन्यः नास्ति, न चापरः। कर्मपाशनिबद्धानां महामोहात्मनां हरे स्मरणान्मोचकः तेषाम् उमापतिरिति श्रुतिः। इन्द्रं प्रति बृहस्पतिः वदति, अतः हरे इति इन्द्रस्य सम्बोधनम्। इन्द्रस्यापि हरिः इति नाम भवति। कर्मपाशनिबद्धानां प्रसिद्धम् अर्थः ज्ञायते। जीवात्मनां बद्धानाम् एवं वर्तते। महामोहात्मनाम् अज्ञानेन आवृतज्ञानाः सन्ति, तादृशानामपि तेषाम् उमापतिः स्मरणमात्रेण मोचको भवति, मुक्तिप्रदो भवति। स्मरणान्मोचकस्तेषाम् उमापतिः इति श्रुतिः। क्षणं मुहूर्तम् अथवा ध्यातः सम्पूजितः स्मृतः प्रदद्यात् आशु कैवल्यं यः तं भज महेश्वरम् इति। क्षणपर्यन्तं वा मुहूर्तकालं पर्यन्तं वा यः ध्यातः परमेश्वरः कैवल्यं प्रयच्छति, अथवा किञ्चित् कालमपि सम्पूजितः कैवल्यं प्रयच्छति, स्मृतः कैवल्यं प्रयच्छति, प्रदद्यात् आशु कैवल्यं शीघ्रमेव कैवल्यं प्रयच्छति यः तं महेश्वरं भज इति बृहस्पतेः इन्द्रं प्रति उपदेशः। तत्रैव षट्चत्वारिंशे आदित्यपुराणे अध्याये षाठ्येनापि नराः नित्यं ये स्मरन्ति महेश्वरं तेऽपि यान्ति तनुं त्यक्त्वा शिवलोकम् अनामयम्। नाम षठकर्म षाठ्यं भक्त्या एते शिवनाम स्मरन्ति इति नास्ति।
शाठ्यं शाभिप्रेत्यैव शाठ्य शाठ्येन माने शाठ्यमार्गेणैव ते शिवं स्मरन्ति महेश्वरं स्मरन्ति तथापि स्मरणं तु जातं साङ्केत्यं पारिहास्यं वा इति न्यायेन भगवन्नाम स्मरणं तु जातम् इति कृत्वा तेषां सर्वपापक्षयः भवति तेऽपि यान्ति तनुं त्यक्त्वा शिवलोकम् अनामयि शिवलोकं गच्छन्ति ते कुलं पवित्रं पितरः समुद्धृताः वसुन्धरा तेन च पावनी कृता सनातनः अनादिः अनन्तविग्रहः हृदि स्थितो यस्य सदैव शङ्करः यस्य हृदये सदा शङ्करः तिष्ठति सनातनः अनादिः अनन्तविग्रहः सर्वस्यापि हृदये तिष्ठति ईश्वरः सर्वभूतानां हृद्देशे अर्जुन तिष्ठति इति भगवद्गीतायाम् उक्तम् परन्तु सदा स्थितः इति यः जानाति तम् उपास्ते तस्य हृदये एव अत्र सर्वदा स्थितिः विवक्षिता एतादृशः यः शिवोपासकः वर्तते तेन तस्य कुलं पवित्रं भवति पितरः समुद्धृता भवन्ति तस्य वासेन वसुन्धरा पावनीकृता भवति इत्येवम् एतत् सर्वमपि तादृशशिवध्यानस्य उत्कर्षं बोधयति तत्रैव एकपञ्चाशदध्याये एकपञ्चाशत्तमे अध्यायेऽपि अस्ति स्थूलानि यानि पापानि सूक्ष्माणि विविधानि च तानि नाशयति क्षिप्रं मुहूर्तं शिवचिन्तनम् एकमुहूर्तकालपर्यन्तं शिवचिन्तनं क्रियते चेत् स्थूलपापानि अपगच्छन्ति सूक्ष्माण्यपि अनेकविधानि पापानि नश्यन्ति अतः शिवध्यानस्य एतादृशं सामर्थ्यं वर्तते तत्रैव चतुष्षष्टितमे आदित्यपुराणे एव चतुष्षष्टितमे अध्याये ब्रह्मः वा सुरापी वा सुरापो वा इति अस्ति तदपि भवितुमर्हति प्रायेण सुरापी इत्यपि दृश्यते अनेक बहुत्र सुरापो वा स्तेयी वा अग्रे स्तेयी इति वर्तते तेन सुरापी इत्यपि भवितुमर्हति स्तेयी वा गुरुतल्पगः यः अन्तकाले शिवं ध्यायेत् शिवसायुज्यम् आप्नुयात् एतानि पापानि तु अतीव महान्ति पापानि महापातकानि एवञ्च तादृशं कर्म कृत्वापि अयम् अन्तकाले शिवं स्मरति चेत् तादृशेभ्योऽपि पापेभ्यः मुक्तः सन् शिवसायुज्यं प्राप्नोति एतावता ग्रन्थः समाप्तः इदानीं किम् अस्मिन् ग्रन्थे एतावता निरूपितम् इति विषयः संक्षिप्य ग्रन्थकारेण कथ्यते एवं सर्वपुराणेषु श्लोकरूपेणैव कथ्यते एवं सर्वपुराणेषु श्रुतिस्मृति आगमादिषु भोगमोक्षप्रदत्वेन शिवध्यानं विधीयते एवञ्च पुराणेषु श्रुतिषु स्मृतिषु आगमेषु सर्वत्र शिवध्यानं भोगप्रदं मोक्षप्रदं च भवति यः भोगमिच्छति तस्य कृते भोगं ददाति मुमुक्षोः कृते मोक्षं ददाति श्रुत्यादि सर्वमानज्ञैः आचार्यैः प्रोक्तवर्त्मना दहरोपासना रीतिः एवं सम्यक् प्रकाशिता एवञ्च अस्मिन् ग्रन्थे ये आचार्याः श्रुत्यादि सर्वप्रमाणज्ञाः ते यथा उक्तवन्तः दहरोपासनाया स्वरूपं प्रोक्तवन्तः तैः प्रोक्तदिशा दहरोपासना रीतिः मया अस्मिन् ग्रन्थे वर्णिता अस्ति मनसि प्रणिधानार्थं पुनः श्लोकैः प्रकाश्यते सा एव रीतिः यद्यपि विस्तरेण उक्ता मध्ये मध्ये अवान्तर विचाराः बहवः आगताः इति कृत्वा सा विषकलितेव भाति अतः एकत्र उपसंहृत्य संक्षेपेण इदानीं प्रदर्श्यते
किमर्थं मनसि प्रणिधानार्थं दहरोपासना रीतिः यथा मनसि सम्यक् दृढ़तया आरूढ़ा भवति तथा पुनः अपि संग्रहेण श्लोकैः निरूप्यते। विविक्तदेश संसेवी इदं सर्वं प्रागुक्तमेव सर्वं प्रागुक्तः एव विषयः संक्षेपेण उच्यते। विविक्तदेश संसेवी शुचिः मौनी सुखासनः एतच्च अस्माभिः कुत्र द्रष्टव्यम् इत्युक्ते अस्मिन्नेव ग्रन्थे 37 पत्रे दृष्टव्यम्। ततः आरभ्य तत्र उक्ता विषयाः सङ्गृहीताः। विविक्तदेशे च सुखासनस्थः शुचिः समग्रीवशिरशरीरः शिरशरीरः अत्याश्रमस्थ सकलेन्द्रियाणि निरुध्य भक्त्या स्वगुरुं प्रणम्य इत्येवं रीत्या क्रमेण उक्तमस्ति। तदेव सर्वं ततः आरम्भः क्रियते। विविक्तदेश संसेवी शुचिः मौनी सुखासनः भूतिभूषित सर्वांगः सर्वत्र भस्माभरणः भवेत् विभूतिभूषितः भवेत् ऋजुकायः समाहितः जितेन्द्रियः निजं भक्त्या प्रणम्य मनसा गुरुं निजं गुरुं मनसा भक्त्या प्रणम्य भक्त्या सह मनसैव प्रणामं कृत्वा यतः इदानीं सः ऋजुकायः उपविष्टः अस्ति गुरोः कृते प्रणामं कृत्वा तत्रापि अस्ति स्वगुरुं प्रणम्य इति। अनन्तरं तेन एवं चिन्तनीयम् अहमेव हरिः साक्षात् सर्वज्ञः पुरुषोत्तमः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् विश्वः नारायणो देवो ह्यक्षरः परमप्रभुः इति ध्यात्वा आत्मानं नारायणरूपेण ध्यात्वा इतः प्राग् निरूपितं नारायणस्यैव दहरोपासनायाम् अधिकारः अस्ति अन्यस्य तादृशं सामर्थ्यं नास्ति इति। अतः अयम् उपासकः किं कुर्यात् आत्मानं नारायणं कल्पयेत् प्रथमतः स्वयं नारायणाभिन्नः जातश्चेत् इदानीं तस्य दहरोपासने अधिकारः सम्पन्नो भवति इति ध्यात्वा पुनः स्वस्य हृदयाम्भोज मध्यमे इदानीम् अयं नारायणः सम्पन्नः एतदीयं हृदयं नारायणस्य हृदयं तत्र हृदयकमलस्य मध्यभागे पुनः प्राणायामैर्विकसिते अयं विषयः अपि पूर्वमुक्तः अस्ति। प्राणायामैर्विकसिते पारमेश्वरमन्दिरे ब्रह्मपुरम् इति अस्य नाम अतः परमेश्वरमन्दिरम् पारमेश्वरमन्दिरे अष्टैश्वर्यदलोपेते विद्याकेसरसंयुते ज्ञाननाळे महत्कन्दे प्रणवेन प्रबोधिते प्रणवेन तस्य प्रबोधनं भवति। तत्र किं ध्यातव्यं विश्वार्चिषं महावह्निं ज्वलन्तं विश्वतोमुखं तत्र कश्चन अग्निः ज्वलति तत् अग्नेः शाखाः नाम ज्वालाः शिखाः शाखाः शिखा इत्युक्ते इदानीम् अग्नेर्ज्वाला एव उच्यते तादृश ज्वालाः सर्वतः प्रसरन्ति तादृशं वैश्वानरं जगद्योनिं शिखातन्विनम् ईश्वरं शिखां तनोतीति शिखातन्वी तादृशम् ईश्वरं तापयन्तं कुत्र अन्वयः परमकारणं चिन्तयेत् इत्यत्र अन्वयः तत्र पारमेश्वरमन्दिरे विकसिते हृदयाम्भोज मध्ये तस्य मध्ये वह्निशिखा अणीयोर्ध्वा इति वर्तते तस्य विवरणमिदं तापयन्तं स्वकं देहम् आपादतलमस्तकं तत्र विद्यमानः सः यः अग्निः अस्ति तस्य अग्नेः औष्णमेव अस्माभिः आपादतलमस्तकम् अनुभूयते निवात दीपवत् तस्मिन् दीपितं हव्यवाहनः अग्निः निवात दीपवत् तिष्ठति अचलः नीलतोयद मध्यस्थं विद्युल्लेखेव भास्वरं नीवारशूकवद्रूपं पीताभासं
विचिन्तयेत् किञ्चित् तत् रूपं तस्य मध्ये वह्निशिखा अणियोर्ध्वा व्यवस्थितः नीलतोयदमध्यस्था विद्युल्लेखेव भास्वरा नीवारशूकवत् तन्वी पीता भास्वति भास्वत्यणूपमा इति विचिन्तयेत् तस्य वह्नेः शिखायास्तु मध्ये परमकारणं चिन्तयेत् परमकारणं कः वर्तते परमात्मा परानन्दः प्रणवार्थो महेश्वरः अस्य व्याख्यानं नापेक्षितम् इदानीं तस्य महेश्वरस्य यानि विशेषणानि उक्तानि तानि विशेषणानि क्रमेण कुत्रचित् व्याख्यानं क्रियते कुत्रचित् केवलं संग्रहः क्रियते ऋतम् अस्य व्याख्यानं वैतथ्यरहितः सत्यं कालत्रयेपि सन् तस्य विवरणमिदं परं ब्रह्म परं तत्त्वम् इति तस्य विवरणं पुरुषः पूर्णविग्रहः सर्वासु पुरुषु शेते इति पुरुषयः पूर्णविग्रहः पुण्यापुण्यादिरहितः विजरः मृत्युवर्जितः अस्य व्याख्यानं न कृतम् विशोकः अस्यापि व्याख्यानं नास्ति विजिघत्सः अन्नभक्षणे रागवर्जितः इति तस्य विवरणं जिघत्सा नाम अन्नभक्षणे इच्छा सा नास्ति अपिपासः तस्य व्याख्यानं पानरागविहीनः नाम पानेच्छारहितः विशदः इत्यस्य अमलः अचिन्त्यः वृत्त्यविषयः मनोवृत्त्यविषयः इत्यर्थे अचिन्त्यः अव्यक्तः विवर्जितः अभिव्यक्तिरहितः वृत्त्यविषयत्वादि सर्वदा व्यक्तः यस्य आवरणमेव न सञ्जातं वस्तुतः तादृशः कथम् अभिव्यक्तो भवति सर्वदा एव प्रकाशमानः वर्तते अनन्तरूपः कालादिपरिच्छेदरहितः अन्तशब्देन परिच्छेदाः त्रिविधाः अन्ताः भवन्ति देशकालवस्तुभेदात् तैः रहितः शिवः तस्य अर्थः कल्याणनिलयः प्रशान्तः मोहवर्जितः प्रशान्त इत्यस्य इदं व्याख्यानम् आमृतश्च आदिमध्यान्तविहीनश्च एक एव हि अयमेव एकः अमृतः आदिमध्यान्तहीनश्च अस्य व्याख्यानं नास्ति विभुः व्यापी विभुशब्दस्य व्याख्यानं व्यापी चिदानन्दः हि आरूपः रूपवर्जितः आरूपः इत्यस्य व्याख्यानं सत्यकामः तथा सत्यसङ्कल्पश्च अस्य व्याख्यानं क्रियते परात्मनि सत्याः कामाः च सन्त्येव किं सत्यकामः इत्यस्य परात्मनि ये कामाः सन्ति ते सत्याः भवन्ति तथा वशी सर्वस्य वस्तुनः सर्वस्य वशी इति बृहदारण्यकोपनिषत् गतस्य विशेषणस्य स्वीकारः ईशानः सर्वभूतस्य इदमपि तत्रैव अस्ति सर्वस्याधिपतिस्तथा ब्रह्मयोनिः इति एकं पदं तस्य अर्थः वेदशिरो लोकेश कारणम् वेदशिरः इत्युक्ते वेदान्तः उपनिषत् लोकेशः इत्युक्ते ब्रह्मा सर्वमपि ब्रह्मशब्देन ग्रहीतुं शक्यते अतः सर्वस्यापि कारणम् परमेश्वरः अस्य अर्थः उत्कृष्टो ब्रह्मादीनां नियामकः प्रभुः सर्वक्रिया धृष्टः सर्वासु क्रियासु अयं उत्साहवान् वर्तते विश्वरूपः अस्य विवरणम् अखिलात्मकः सर्वात्मा इति कृष्णपिङ्गलः ईशाङ्गसंयुक्त अर्धाङ्गसुन्दरः ईशा पार्वती तदीय अंगसंयुक्त अर्धांगः अयं वर्तते अतः कृष्णपिङ्गलः द्वेधा व्याख्यानं कृतं शङ्करनारायणात्मा वर्तते इत्यपि व्याख्यानं वर्तते अर्धनारीश्वररूपेण अस्ति इत्यपि उक्तम् ऊर्ध्वरेताः
इत्यस्य व्याख्यानं दीप्ततपाः जटाभूत्यक्षभूषणः। जटा भूतिः इत्युक्ते भस्म, अक्षशब्देन रुद्राक्षं, रुद्राक्षमाला, एतत् सर्वं तस्य भूषणरूपेण वर्तते। नियतः ज्ञानसम्पन्नः स्वात्मध्यानपरायणः विरूपाक्षः आयुग्मनेत्रः त्रिनेत्रः विशोकस्तापवर्जितः उमासहायः तस्य विवरणं चिच्छक्तिसहितः साम्बविग्रहः त्रिलोचनः वीतिहोत्रसोमभास्करलोचनः चन्द्रसूर्य अग्निलोचनः भगवान्। नीलकण्ठः तस्य विवरणं कालकण्ठः सर्वतापनिवारकः प्रशान्तः सुप्रसन्नाक्षः प्रसन्नमुखपङ्कजः। व्याख्यानं नापेक्षते। अद्भुतः विस्मयकरः तस्य विवरणं सर्वलोकविलक्षणः। एवं भूतः तारवाच्यः अयमेव ओङ्कारः, ओङ्कारवाच्यः। तादृशः ओङ्कारवाच्यः यः परमेश्वरः सर्वात्मा अहम् इति अहङ्ग्रहोपासना। सर्वात्माहं महेश्वरः। प्रारब्धे फलशान्ते तु वा नाडीरश्मि समन्वितः मूर्धद्वारा विनिर्गत्य अर्चिरादिपथा ह्यहम्। मम भाति इदानीं यत् प्रारब्धं शरीरं वर्तते तदेव प्रारब्धफलम्। इदं यदा शाम्यति, इदं शरीरं यदा पतति तदा अर्चिरादिमार्गेण अहं ब्रह्मलोकं गमिष्यामि इति स्वस्य उपासनाफलरूपेण या गतिः प्राप्यते तस्यापि उपासनाकाले अनुसन्धानं कर्तव्यम्। अतः अनेन उपासनेन मम किं फलं भविष्यति इत्येतदपि उपासनायां ध्यातव्यमस्ति। अनेकत्र इदं वर्तते। शाण्डिल्यविद्यादावपि एतमितः प्रेत्य अभिसम्भवितास्मि इति आयाति। अतः मया अनेन मार्गेण एवं गन्तव्यम् इति इदानीमेव चिन्त्यते। अत्र एकवारं तत्र लिखितपुस्तके कथमस्ति इति पश्यामि। प्रारब्धे फलसाम्ये तु इति दृश्यते। प्रारब्धे फलसाम्ये तु नाडीरश्मि समन्वितः। अस्तु, तात्पर्यम् अवगम्यते। एतदेव स्यात्। उभयमपि तथा समीचीनम् इति न भाति। इदं पाठद्वयमपि किञ्चित् सापेक्षमेव अस्ति। अस्तु, मम तु एवं भाति, यदा प्रारब्धफलं शरीर आरम्भकं कर्म समाप्तं भवति तदा अर्चिरादि नाडीरश्मि समन्वितः इदमपि प्रागुक्तम्। आदित्यमण्डलात् अस्य मूर्धन्य नाडी यत्र निष्क्रामति तद्देशे रश्मिसम्बन्धः वर्तते इति। मूर्धद्वारा विनिर्गत्य अर्चिरादिपथा हि अहम् आतिवाहिकदेवैश्च नीतः विद्युत् स्थलावधि। विद्युल्लोकपर्यन्तम् आतिवाहिकाः देवाः मां नयन्ति। ततः परम् एतेषां नयन सामर्थ्यं नास्ति। ब्रह्मलोकात् आगतेन बहुमान पुरस्सरम् अमानवेन देवेन नीतः ब्रह्मसभां पुनः। ब्रह्मसभां नीतः भवेयम् अहम्, अग्रे एवं भविष्यति इति इदानीं चिन्तनं। विद्युल्लोके ब्रह्मलोकात् कश्चन अमानवः पुरुषः आगच्छति, आगत्य उपासकं नयति ब्रह्मलोकं प्रति। ब्रह्मभावं प्राप्य ततः ब्रह्मणा सह मुक्तिमान्। तत्रैव ब्रह्मलोके ऐश्वर्यम् अनुभूय ब्रह्मणा सह ते सर्वे सम्प्राप्ते प्रतिसञ्चरे परस्यान्ते कृतात्मानः प्रविशन्ति परं पदम् इति तत्रैव अहं मुक्तिं प्राप्स्यामि। एवं
इदं सर्वं कुत्र अस्ति एवं चिन्तनं करणीयमिति दहरविद्याङ्गमन्त्रे अस्ति। एवं दहरविद्याङ्गमन्त्रात् श्यामादितीरिता श्यामाच्छबलं प्रपद्ये शबलाच्छामं प्रपद्ये इति मन्त्रः अस्ति। तस्य मन्त्रस्य विवरणं जातं। तत्र अयमर्थः उक्तः अस्ति। उदीरितार्थध्यानाच्च ब्रह्माहमिति निश्चयः। एवञ्च अत्र मन्त्रे उक्तः यः अर्थः तेन अयं निश्चयः भवति, अहं ब्रह्मास्मि इति यः तत्त्वनिश्चयः वर्तते सः मन्त्रात् ज्ञायते। एतावता सर्वम् उपासनस्य स्वरूपं सङ्ग्रहेण उक्तम्। इतोपि सङ्ग्रहेण वक्तव्यं चेत् पुनरुच्यते। इतोपि सङ्ग्रहेणैव पूर्वोक्तं पुनरीर्यते। एतदपेक्षयापि स्वल्परूपेण मनसि धारणार्थं सूरोक्तायां संहितायाम् आदरेण सौरपुराणे इति मन्ये सौरपुराणे अयं विषयः सम्यगुक्तः अस्ति। विविक्तसेवी लघ्वाशी सुखासीनः जितेन्द्रियः समग्रीवशिरः कायः शुचिः भस्मावगुण्ठितः त्रिपुण्ड्रधारणैर्युक्तः गुरुभक्तिसमन्वितः हृत्पुण्डरीकमध्ये तु शिवं सत्यादिलक्षणं सर्वस्य जगतः साक्षात् सृष्टिस्थित्यन्तकारणं सृष्टिस्थितिसंहारं प्रति सर्वस्य जगतः सृष्टिस्थितिसंहारकारणं स एव परमेश्वरः। तादृशस्य रूपं कथम् इदानीं ध्येयम्? उमासहायं कल्याणं नीलकण्ठं त्रिलोचनं प्रशान्तं प्रभुम् ईशानं ध्यायेन्नित्यम् अतन्द्रितः। इतोपि संक्षेपेण जातम्। ध्यानेनैव शिवज्ञानं ज्ञानान्मुक्तिर्न कर्मणा। अनेन ध्यानेन किं सिद्ध्यति? ज्ञानं सिद्ध्यति। एतादृशध्यानं ब्रह्मलोकं गतस्य ज्ञानाय कल्पते। तत्र ज्ञानं भविष्यति। अस्य ज्ञानान्मुक्तिः तेन च मोक्षः भविष्यति। मुक्तिः ज्ञानादेव न कर्मणा। कर्म तु ज्ञानहेतुः स्यादिति तत्त्वविदां सिद्धिः। कर्म सर्वथा नापेक्षितमिति न, चित्तशुद्धिद्वारा ज्ञानोत्पत्तौ कर्मणः अपि हेतुत्वं वर्तते। शिवराघवसंवादे पाद्मे इति समीचीनं। पाद्मे चैवम् उदीरितम्। पादे इति वर्तते, पाद्मे इति ब्राकेट् मध्ये अस्ति, तत् समीचीनं भाति। पद्मपुराणेपि शिवराघवसंवादे इदमेव उक्तमस्ति। तद् उक्तं तदग्रे उच्यते। हृत्पुण्डरीकनिलयं विशुद्धं विरजं तथा विशोकञ्च विचिन्त्य अत्र ध्यायेन्मां परमेश्वरम्। हृत्पुण्डरीकनिलयतया पूर्वं हृत्पुण्डरीकादिकं ध्यात्वा तत्र मां परमेश्वरं ध्यायेत्। अचिन्त्यरूपम् अव्यक्तम् अनन्तम् अमृतं शिवम् आदिमध्यान्तरहितं प्रशान्तं ब्रह्म कारणम् ईशं विभुं चिदानन्दम् आरूपम् अजम् अद्भुतं शुद्धस्फटिकसङ्काशम् स्पष्टं वर्तते। उमादेहार्धधारिणं पूर्वमपि उक्तम् इदमेव। व्याघ्रचर्माम्बरधरम् इदं नूतनमस्ति। व्याघ्रचर्माम्बरधरत्वम् इतः प्राक् न आगतम्, इदानीमस्ति। नीलकण्ठं त्रिलोचनम् इदमस्ति। जटाधरं चन्द्रमौलिं नागयज्ञोपवीतिनम् इदमपि नूतनम्। व्याघ्रचर्मोत्तरीयञ्च उभयत्र व्याघ्रचर्मैव। अधोवस्त्ररूपेणापि व्याघ्रचर्म, उत्तरीयम् इत्युक्ते उपरि वस्त्रं यदस्ति अङ्गवस्त्रमिति उच्यते, तद्रूपेणापि व्याघ्रचर्म। व्याघ्रचर्मोत्तरीयञ्च वरणीयम् इत्यर्थः। अभयप्रदं कराभ्याम् ऊर्ध्वस्थहस्ताभ्यां बिभ्राणं परशुं मृगम्। उपरि ऊर्ध्वहस्तौ यौ चत्वारः हस्ताः, तत्र ऊर्ध्वमुखौ द्वौ हस्तौ, तत्र एकेन परशुम् अपरेण मृगञ्च दधानम्। कोटि मध्याह्नसूर्याभं। मध्याह्नसूर्यस्य तु प्रकाशः अधिकः, अतः कोटि मध्याह्नसूर्याभं चन्द्रकोटिसुशीतलम्। परस्परविरुद्धतया भाति। मध्याह्नसूर्यः इत्युक्ते अतीव तापकः इति प्रतिभाति, परन्तु तथा नास्ति। चन्द्रकोटि
सुशीतलम् इत्युक्ते तदपेक्षा कोटिगुणित शीतलता शीतलः वर्तते। चन्द्रसूर्य अग्निनयनं स्मेरवक्त्रसरोरुहं भूतिभूषितसर्वाङ्गं सर्वाभरणभूषितं ध्याये मां ध्यायेत्। पूर्वत्र अन्वयः ध्यायेन्मां परमेश्वर। आत्मार्पणे शिवध्यानम् एवं दीक्षितवर्णितम्। आत्मार्पणस्तुतौ अप्पयदीक्षितेन्द्रैरपि इदानीम् उक्तरीत्यैव शिवस्य ध्यानं वर्णितमस्ति। चारुस्मेराननसरसिजं चन्द्ररेखावतंसं फुल्लन् मल्लीकुसुमकलिका दामसौभाग्यचोरम् अन्तः पश्यामि अचलसुतया रत्नपीठे निषण्णं लोकातीतं शिवद सततं रूपमप्राकृतं ते। हे शिवद, तव ते अप्राकृतं रूपं सततं स्मरामि। पश्यामि, स्मरामि न पश्यामि, साक्षात् दर्शनम् अत्र अस्ति। तच्च कीदृशम् अप्राकृतं रूपमस्ति तत् प्रदर्श्यते। चारुस्मेर आननसरसिज, मुखकमलम् अतीव स्मितयुक्तं वर्तते। चन्द्ररेखावतंसं, चन्द्रार्धचूडं वर्तते। फुल्लन् मल्लीकुसुमकलिका दाम सौभाग्यचूड, फुल्लन् विकसन् मल्लीकुसुमकलिका दाम। दाम इत्युक्ते अस्माभिः शरम् इति उच्यते खलु, तदेव विवक्षितं। तथा बन्धनं कृत्वा यत् स्थापितमस्ति तस्य यत् सौभाग्यं सौन्दर्यं तस्य चोरं तच्चोरयति इत्युक्ते तदपेक्षया अधिकसुन्दरम् इत्यर्थः। एतादृशं तव अप्राकृतं रूपम् अचलसुतया सह रत्नपीठे निषण्णम् अहम् अन्तः पश्यामि, हृदये पश्यामि। एवञ्च धरविद्यायां यादृशं परमेश्वरस्य रूपं ध्यातव्यमस्ति तदत्र निरूपितम्। शिवरहस्येऽपि वर्तते। श्रीविश्वेशम् उमासहायम् अनघं विश्वात्मकं चिद्घनं सत्यज्ञानमनन्तमक्षरमजं निर्लेपमेकं प्रभुम् ओङ्कारात्मकमक्षरं परतरं ब्रह्मादिभिर्भावितं सानन्दं हृदि भावये भवभयध्वान्तेन्दुम् आनन्ददम्। श्रीविश्वेशं ध्यायते। उमासहायम् इत्यपि प्रसिद्धम्। अनघम्, अघरहितं, दोषरहितं, विश्वात्मकं, चिद्घनं, सत्यज्ञानमनन्तम्, अक्षरम्, अजं, निर्लेपम्, असङ्गम् इत्यर्थः। एकं प्रभुम्, सर्वमपि द्वितीयान्तं हृदि भावये इत्यत्र अन्वेति। ओङ्कारात्मकम् अक्षरं परतरं ब्रह्मादिभिर्भावितं, ब्रह्मादिभिरपि भावितं नाम उपासितम् अथवा ध्यातम्। एतादृशं भगवतः रूपं श्रीविश्वेशं हृदि भावये, सानन्दं हृदि भावये। पुनः अन्तिमम् एकं विशेषणं भवभयध्वान्तेन्दुम् आनन्ददम्। सानन्दम् इति प्रथमतः स्वस्य रूपम् आनन्दस्वरूपम् इति, इदानीम् उपासकस्य आनन्दप्रदम् इति आनन्ददम्। भवभयस्य कारणीभूतं यद्ध्वान्तम् अज्ञानं तादृश अज्ञानान्धकारस्य निवर्तक चन्द्ररूपम्। चन्द्रप्रकाशेनापि अन्धकारो निवर्तते, अतएव किञ्चित् दृश्यते चन्द्रप्रकाशेऽपि। तादृशं श्रीविश्वेशं भावये। तदनन्तरं कालिदासीयश्लोकः आगतः। वेदान्तेषु यमाहुरेकपुरुषं व्याप्य स्थितं रोदसी यस्मिन् ईश्वर इत्यनन्यविषयः शब्दो यथार्थाक्षरः अन्तर्यश्च मुमुक्षुभिर्नियमितप्राणादिभिः मृग्यते सस्थाणुः स्थिरभक्तियोगसुलभः निःश्रेयसायास्तु वः। एकः पुरुषः, पुरुषः इति शब्देन वेदान्तेषु अयमेव ईश्वरः उच्यते।
अयञ्च व्याप्य रोदसी व्याप्य स्थितः इत्युक्ते विभुः इत्यर्थः, सर्वव्यापी। अस्य ईश्वरः इति यथार्थाक्षरः शब्दः इत्युक्ते अन्वर्थं नाम, केवलं नाम नास्ति, निरर्थकं नाम नास्ति, एवञ्च यथार्थाक्षरः। पुनश्च अयम् ईश्वरशब्दः अनन्यविषयः इत्यपि वर्तते। ईश्वरः इत्युक्ते अयमेव, अन्यस्य कृते अयं शब्दः न प्रयुज्यते, न प्रतीयते अस्मात् शब्दात् अन्यः कोऽपि। केवलः ईश्वरशब्दः परमेश्वरस्यैव वाचकः। एवं मुमुक्षुभिः नियमितप्राणादिभिः बाह्यविषयात् व्यावृत्तचक्षुरादिभिः व्यावृत्तेन्द्रियैः एवं प्राणायामेन मनसः अपि उपसंहारं कृतवद्भिः मुमुक्षुभिः यः अन्तः मृग्यते, बहिर्मार्गणं नास्ति, बहिरन्वेषणं न, अन्तरेव तैः आत्मा अन्वेष्यते, अतः मृग्यते इति उक्तं। सः स्थाणुः स्थिरभक्तियोगसुलभः, भक्तियोगेन अतीव सुलभतया प्राप्तुं शक्यः। सः निःश्रेयसायास्तु वः, भवतां निःश्रेयसाय भवतु इति प्रार्थना। ब्रह्मेति व्यपदिश्यते श्रुतिषु यः ख्यातः पुराणेष्वपि, ब्रह्माणं जगदादिभूतम् असृजत् यः सेन्द्रनारायण, असृजत् इति भवितव्यम्, असृजन् इति न। यत्रैव व्यवतिष्ठते च सकलाधिष्ठातृभावः स वः, साम्बः शम्भुः अनम्बरः अम्बरगतः श्रेयो विधत्तां शिवः। श्रुतिषु ब्रह्मेति शब्देन अयमेव व्यपदिश्यते, पुराणेष्वपि अयं ख्यातः, ब्रह्मेति ख्यातः। कथं ख्यातः वर्तते? ब्रह्माणं जगदादिभूतम् इन्द्रेण नारायणेन च सह यः असृजते, अयमेव परमेश्वरः तेषां स्रष्टा, यो ब्रह्माणं विदधाति पूर्वम् इति वर्तते। इन्द्रनारायणादीनामपि स्रष्टा इति वर्तते अनेकेषु स्थलेषु। सकलाधिष्ठातृत्वं सर्वनियामकत्वम् इति अयमंशः अत्रैव एकस्मिन् भवितुमर्हति, नान्यत्र। यत्रैव व्यवतिष्ठते च सकलाधिष्ठातृभावः, यः एतादृशः वर्तते सः साम्बः शम्भुः अम्बरः, अम्बररहितः, अथ च अम्बरगतः। अनम्बरः इत्युक्ते वस्त्ररहितः इति अर्थः भवति। अम्बरगतः इति वक्तव्यं चेत् तदानीं हृदयाकाशगतः। तत्र हृदयाकाश शब्देन अव्याकृतम् आकाशं स्वीकृत्य अव्याकृत आकाशे अयम् उपलभ्यते, हृदयपुण्डरीकमध्ये इति। अम्बरगतः श्रेयो विधत्तां शिवः, एतादृशशिवः श्रेयः विधत्ताम्। देहार्धयोगशिवयोः स श्रेयांसि तनोतु वः, दुष्प्रापमपि यत्स्मृत्या जनः कैवल्यम् अश्नुते। सः देहार्धयोगः, शिवयोः देहार्धयोगः, अर्धनारीश्वर रूपस्मरणमिदं। तत्र यः देहार्धयोगः वर्तते शिवयोः, शिवश्च शिवा च शिवौ, तयोः यः देहार्धयोगः वर्तते सः वः युष्माकं श्रेयांसि तनोतु इति आशीर्वादः। तेन कथं तेन श्रेयांसि भवितुमर्हन्ति इत्युक्ते, यत् स्मृत्या जनः दुष्प्रापमपि कैवल्यम् अश्नुते। कैवल्यं दुष्प्रापम् इति प्रसिद्धिः, परन्तु एतस्य स्वरूपस्य स्मरणेन दुष्प्रापमपि कैवल्यं जनः प्राप्नोति। ग्रन्थः समाप्तः। इतः परम् अन्तिमः श्लोकः। एतादृशग्रन्थरचनायां प्रवृत्तिः कथं जाता स्वस्य इति उच्यते। एषा त्र्यम्बकमखिनः
श्रीरामेन्द्रस्य वरदराजस्य शङ्करनारायणमखिवरस्य च अभ्यर्थनावशात् रचिता एषा दहरविद्याप्रकाशिका। एतेषां बहूनाम् अभ्यर्थनावशात् रचिता। केषाम् अभ्यर्थनावशात् इत्युक्ते त्र्यम्बकमखिनः। त्र्यम्बकरायमखी प्रसिद्धः ग्रन्थकारः वर्तते। धर्माकूतव्याख्याता वा धर्माकूतम् इत्यादि व्याख्यानकर्ता अनेकग्रन्थकर्ता वर्तते। तस्य श्रीरामेन्द्रस्य रामेन्द्र इन्द्रशब्दप्रयोगात् अयं यतिवरः इति प्रतीयते। वरदराजस्य अयमपि अयं कः इति न ज्ञायते। वरदराजः इति बहवः आचार्याः आसन्। शङ्करनारायणमखिवरस्य अयमपि कश्चित् दीक्षितः इति ज्ञायते। शङ्करनारायणमखिवरस्य च एतेषां सर्वेषाम् अभ्यर्थनावशात् इयं दहरविद्याप्रकाशिका रचिता। तदनन्तरम् अन्ते शिवस्य नामाष्टकम् अत्र वर्तते। अस्य नामाष्टकस्य विषये शिवतत्त्वविवेके अतीव विशिष्य वर्तते। माहात्म्यं बहु वर्णितमस्ति। सः श्लोकः अत्र उदाहृतः अस्ति। शिवो महेश्वरश्चैव रुद्रविष्णुः पितामहः संसारवैद्यः सर्वज्ञः परमात्मेत्युदाहृतः। एतावता मङ्गलेन अयं दहरविद्याप्रकाशिका ग्रन्थः समाप्तिं प्राप्नोति। इति श्रीमत्परमहंसपरिव्राजकाचार्य अभिनवनारायणेन्द्र सरस्वती पूज्यपादशिष्य श्रीमत्परमशिवेन्द्र सरस्वती विरचिता दहरविद्याप्रकाशिका समाप्ता। श्री सांब शिवाय नमः। श्री गुरुभ्यो नमः। शुभमस्तु। जय जय शंकर। अपार करुणा सिंधुं ज्ञानदं शांतरूपिणं श्री चंद्रशेखर गुरुं प्रणमामि मुदान्महम्। देवे देहे च देशे च भक्त्यारोग्य सुखप्रदम् उध पामर सेव्यन्तं श्री जयेन्द्रं नमाम्यहम्। नमामः शंकरान्वाख्य विजयेन्द्र सरस्वतीं श्री गुरुं शिष्टमार्गानुनेतारं सन्मतिप्रदम्। विशेषतः सदाशिव श्री ब्रह्मेन्द्र धृत स्वपद पादुकान् धीरान् परशिवेन्द्रार्यान् ध्यायामि सततं हृदि। सदाशिव समारंभां शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तां वन्दे गुरुपरम्पराम्। अस्मदाचार्यवर्येभ्यः ब्रह्मश्री महामहोपाध्याय मणिद्रविडशास्त्रिवर्येभ्यः नमस्कारान् विज्ञप्य प्रायेण सार्धैकवर्षकालात् आरभ्य इति मन्ये पूज्य श्री काञ्चीकामकोटिमूलाम्नाय सर्वज्ञपीठाधीश्वर श्रीमत्परमशिवेन्द्र सरस्वती श्रीचरणानाम् आराधना दिवसे एकस्मिन् दिने इयं व्याख्यानमाला आरब्धा इति स्मरामि। तस्मिन् दिवसे मया तत्र श्वेतारण्यक्षेत्रादेव आरम्भे किञ्चित् भाषितमासीत्। तदनु आचार्यचरणानाम् उपन्यासमालायाः उपक्रमप्रार्थनापि अस्माभिः कृता। आस्तिकवर्याणां श्रीमती विद्याजयरामन् प्रभृतीनां प्रोत्साह प्रार्थनया अस्मदाचार्यवर्यैः इयम् अस्माकं कामकोटिपीठाधीश्वराः तस्मिन् काले कथं शास्त्रग्रन्थान् कूलङ्कषरूपेण आलोडितवन्तः परिशीलितवन्तः पुनः स्वयमेव तादृशानपि शास्त्रग्रन्थान् रचितवन्तः इत्येतत् तत्र तत्र काले समुत्पन्नानां कामकोटिपीठाधीश्वराणां चरित्रे द्रष्टुं शक्यते। तत्र बहवः ग्रन्थाः अधुनापि उपलभ्यन्ते। तत्र प्रायेण अत्यन्तं भगवत्पादकालिकानाम् अथवा तदुत्तर स्वल्पशताब्द्युत्तरकालिकानाम् आचार्याणां कालात् परं मध्ये बहूनां शताब्दीनां कालः किञ्चित् अन्वेषणीयो वर्तते। तस्य कालस्य ग्रन्थाः कुत्र वर्तन्ते इत्यादिकम् अन्वेषणीयं वर्तते। परन्तु इमे श्री परमशिवेन्द्र सरस्वती श्रीपादाः वर्षाणां 5 शतकात् पूर्वं प्रायेण ते आसन्निति ज्ञायते। आधुनिकमानेन 16 शताब्द्याः उत्तरभागे
पञ्चाशीत्युत्तर पञ्चदशसहस्रशततमे वर्षे तन्नाम पञ्चशताधिकसहस्रतमे वर्षे तेषां सिद्धिः श्वेतारण्यक्षेत्रे सञ्जाता इति ज्ञायते। अतः ततः प्रागेव ते एतादृशान् ग्रन्थान् रचितवन्तः। तत्र एका काचन विशिष्टा दृष्टिः तेषां बहुविधेषु ग्रन्थेषु तैः विरचितेष्वपि अनुस्यूतरूपेण काचन विचारधारा तेषां वेदान्तनामरत्नसहस्रम् इत्येको ग्रन्थः वर्तते। इयं तत्र धर्मविद्याप्रकाशिका इयं या अधुना आचार्यचरणैः उपन्यस्य पूरिता पारिता च वर्तते सा एका वर्तते। तत्र वेदसारशिव सहस्रनामस्तोत्रस्य भाष्यमेकम् आचार्यचरणैः तत्र श्रीमत्परमशेन्द्र सरस्वती श्रीपादैः विरचितम् इति उपलभ्यते। एवं सुबहवः ग्रन्थाः सामान्याः अस्माकं श्री सदाशिवब्रह्मेन्द्राः विशिष्य वदन्ति अस्माकम् आचार्यचरणैः नामसाहस्र मध्यगान् कांश्चिद् नाममणीन् पद्यदामभिर्ग्रथयाम्यहम् इति स्वीये ग्रन्थे तत्र आत्मानुसन्धानम् इति स्मरामि। तत्र अस्मदाचार्यवर्यैः निबद्धानि तानि तत्र वेदान्तनामरत्नसहस्रे निबद्धानि कानिचिन् नामानि अहम् अत्र सङ्गृह्णामि इति तत्र सदाशिवब्रह्मेन्द्राः वदन्ति। एवं तत्र तेषां विशिष्य सदाशिवब्रह्मेन्द्राणां गुरवः इति कदाचित् व्यावहारिकरीत्या पितुरपेक्षया पुत्रस्य ख्यातिः अधिका भवति इत्यादि रीत्या गुरोरपेक्षया शिष्यस्य लोके प्रसिद्धिः अधिका वर्तते। सदाशिवब्रह्मेन्द्राणां लोके प्रसिद्धिरधिका वर्तते। अतः सदाशिवब्रह्मेन्द्राणां गुरवः इति अस्मिन् काले एतेषां परिचयः कदाचित् कर्तव्यः आपतति। परन्तु तेन तेषां गुरुवर्याणां कीदृशः महिमा आसीत्, कीदृशं तेषां पाण्डित्यम् आसीत्, सदाशिवब्रह्मेन्द्राः इति जीवन्मुक्तस्वरूपस्य आदर्शभूताः इति प्रायेण सर्वैः निस्सन्देहं निराक्षेपम् अङ्गीक्रियते। तादृशानां महात्मनां गुरवः तत्र भावाद्वैतं सदा कुर्यात् क्रियाद्वैतं न करिहिचित् अद्वैतं त्रिषु लोकेषु नाद्वैतं गुरुणा सह इत्यादिभिर्वचनैः प्रतिपादितया रीत्या ते सदाशिवब्रह्मेन्द्राः स्वेषु गुरुषु परमशिवेन्द्र सरस्वती श्रीपादेषु निरवधि संस्कृति नीरधि निपतित जनतारण स्फुरन् नौकां परमत भेदन घुटिकां परमशिवाचार्य पादुकान् नौमि इत्यादिना पुनः तत्र देशिकानुग्रहोत्तुंग तरंग शिशिराशयः इति तत्र आत्मविद्याविलासे वा भवतु तत्र स्वप्नोदिते वा भवतु अथवा तत्र विषयेषु निर्व्यपेक्षं विमलतरज्ञान सम्पदध्यक्षं परमकरुणार्द्रवीक्षं परमशिवाचार्य पादमद्राक्षं अरहन्त महन्त तत्र अन्तेपि जगद्गुरुरत्नमालायाः अन्तेपि तमहं सदयं प्रणुदन् मे प्रमादवत्ताम् हृदये स पदं सदा विधत्तां सदयं मे प्रणुदन् प्रमादवत्ताम् इति तथा स्वीयान् गुरून् भक्तिपूर्वकं तेषां करुणामयत्वं तेषां ज्ञानमयत्वं च उपश्लोकयन्ति श्रीमत् सदाशिवब्रह्मेन्द्र सरस्वती श्रीपादाः। तादृशानां गुरवः इति अस्माभिः यतः अस्माकं तावत् अस्मत् प्रसिद्धानुसारेण एव तत्र पूर्वेषाम् अज्ञाततराणाम् अज्ञात विषयाणाम् अनुमानं कर्तव्यमस्ति। अतः तादृशरीत्या सदाशिवब्रह्मेन्द्राणां गुरवः चेत् तेषां स्वरूपं तेषां महिमा कीदृशः स्यात् इति विभावयितुं शक्यते। अतः तेषां ग्रन्थान् प्रतिपदं प्रतिपङ्क्ति व्याख्यातवताम् अस्मत् वेदान्तमीमांसाद्याचार्यवर्याणां पूज्य श्री महामहोपाध्याय मणिद्रविडशास्त्रिपादानां श्रीमठपरतः अपि च आस्तिक जनसमुदाय कामकोटि भक्तसमुदाय परतः अहं तेभ्यः कृताञ्जलिर्भूत्वा तेषां नमस्कारानेव कृतज्ञतानिवेदनस्थाने निवेदयामि। एतदेव संक्षेपेण अहं द्रविडभाषायामपि तदेवं वा अथवा मास्तु वा संस्कृतेनैव सर्वापि उपन्यासमाला संस्कृतेनैव जाता अस्ति। तथापि तत्र कदाचित् अन्येषामपि अवगमनाय किञ्चित् संक्षेपेण वदामि। நம்மளுடைய ஸ்ரீ காஞ்சி காமகோட்டி மூலாம்நாய சர்வஜ்ஞபீഠமானது ஸ்ரீமத் சங்கர பகவத்பாதாச்சாரியர்களாலே 2500 சொச்சம் வருஷங்களுக்கு முன்னாடி பிரதிஷ்டாபனம் பண்ணப்பட்டதான பீடம். அதுல அநேக மகான்கள் அவதரிச்சு அந்தந்த காலத்துல பலவிதமான ரீதியில மூலமாக பகவத்பாதாள் பண்ணினதான காரியமாகிய அத்வைத சித்தாந்த பிரதிஷ்டாபனத்தையும் அதே போல லோகத்துல தர்மத்தை சம்ரக்ஷணம் பண்றதையும் அவாவா அந்தந்த காலத்துல நடத்தி கொடுத்திருக்கா.
அதுல ஒரு விசேஷமாக, அதாவது ஆஞ்சநேய சுவாமிய ராமாயணத்துக்கு மணிமால மத்தியமணியாக சொல்லுவா. அந்த ரீதியில இங்க ஸ்ரீ சதாசிவ பிரம்மேந்திரால எத்திபி பீட்டாதீஸ்வரால இந்த பரம்பரையில இத பீட்டாதிபத்திய ஸ்தானத்துல அவ அவதூத ஸ்வரூபமா வந்துட்டதுனால இருக்கலையே தவிர இந்த பரம்பரையில இருந்து உத்பவிச்சதான ஒரு பெரிய தேஜஸாக அவ பிரகாசிக்க கூடியவா. அவளுடைய குருநாதாளாகிய ஸ்ரீ பரமசிவேந்திர சரஸ்வதி ஸ்ரீபாதாள் இந்த காஞ்சி காமகோடி பீட்டத்தினுடைய 57வது ஆச்சாரியாளாக இருந்து அவ இன்றைய லௌகிக கணக்குப்படி 1585வது வருஷம் அவ ஸ்ராவண மாச சுக்லபக்ஷ தசமி திதி அன்னைக்கு அங்க ஸ்வேதாரண்யம்னு சொல்லக்கூடியதான ஒரு புண்ணியக்ஷேத்திரத்துல அங்க பிரம்மஜானாம்பிகா சமேத ஸ்வேதாரண்யேஸ்வர சுவாமி இருக்கக்கூடியதான க்ஷேத்திரத்துல பிரம்ம விஜான வரிஷ்டாளாக இருக்கக்கூடிய அந்த ஆச்சாரியா ஸ்ரீ பரமசிவேந்திர சரஸ்வதி ஸ்ரீபாதாள் அங்க நிர்விகல்ப சமாதியில் இருக்கிறார்கள் அப்படின்னு பிராச்சீனமா இந்த அதிஷ்டானத்தை குறிச்ச கல்வெட்டுகள் எல்லாம் போடுவா. அந்த ரீதியில அந்த நிர்விகல்ப சமாதியில இருந்துட்டு இன்னைக்கும் அவளும் அங்க கருணாமூர்த்தியாக இருந்துட்டு பக்தாளுக்கு அனுகிரகம் பண்ணிட்டு இருக்கா. இன்னைக்கும் சதாசிவ பிரம்மேந்திராள் நெரூர்ல எந்த அளவுக்கு சாநித்தியமாக இருக்காளோ அதே அளவுக்கு தன்னுடைய குருநாதாளுடைய சந்நிதியாகிய திருவெண்காட்டிலையும் சாநித்தியமாக இருந்துட்டு இருக்கா அப்படிங்கிறது பக்தாளுடைய ஒரு திருடத்தரமான விசுவாசம். அப்படி அவ ஒரு ஆஞ்சநேய சுவாமியை போல ராமரிடத்துல ஆஞ்சநேய சுவாமி இருக்கிறா போல இன்னைக்கும் தன்னுடைய அப்படிப்பட்ட ஞானிகள்ல கரை சிறந்தவராக கருதப்படக்கூடிய சதாசிவ பிரம்மேந்திராலும் இந்த பரமசிவேந்திராளுடைய அதிஷ்டான சந்நிதியில இன்னைக்கும் குருவனுடைய ஆக்ஞையை நிறைவேற்றுறதுக்காக ஆஞ்சநேய சுவாமியை போல காத்துட்டு இருக்கான்னு சொல்லக்கூடியதான ஒரு ஸ்திதியில அப்படிப்பட்டவாளான அந்த பரமசிவேந்திராள் விசேஷமாக இந்த ஹிருதய புண்டரீகத்துல இருக்கக்கூடியதான ஹிருதய கமலம் அப்படின்னு நம்ம சொல்றோமே, அது அநேக வேத உபனிஷத்து வாக்கியங்கள்ல பிரதிபாதிக்கப்பட்டு அதை வர்ணிக்கப்பட்டிருக்கு. அதற்குள்ள பரமாத்மா இருக்கார் அப்படிங்கிறத தியானம் பண்றதுங்கிறத ரொம்ப வசத்தியான ஒரு வித்தியாக தகர வித்யா சொல்லியிருக்கு. அது அநேக உபனிஷதாதி பிரமாணங்கள்ல சொல்லப்பட்டதான விஷயங்களை நம்ம பூர்வ ஆச்சாரியாள் ஸ்ரீ பரமசிவேந்திர சரஸ்வதி ஸ்ரீபாதாள் ரொம்ப ஒரு விஸ்தாரமான பரிசிரமத்துல கிரந்த பரிசிரமப்பட்டு அத்தனை கிரந்தங்கள்ல இருந்து தசபுராண சங்கிரகம்னு இதே அந்த ஹிருதய புண்டரீகத்துல அந்த அஜபான் நடனமாக தியாகராஜ சுவாமி பெருமாள் சிவசிய ஹிருதயம் விஷ்ணு விஷ்ணோஷ்ட ஹிருதயம் சிவான்னு சொல்லக்கூடிய ரீதியில பகவான் மகாவிஷ்ணுவனுடைய ஹிருதயத்துல பரமேஸ்வரன் அந்த அஜபா நடனமாக ஆடுறாருன்னு சொல்லுவார். அந்த திருவாரூர் கஷேத்திரத்தினுடைய மகாத்மியத்தை பத்தியும் பரமசிவேந்திரால் இது பண்ணியிருக்காங்க. இந்த ரீதியில ஆச்சாரியால் பரமசிவேந்திரால் நிறைய சிந்தனம் பண்ணியிருக்காங்கிறத நாம இதுல இருந்து புரிஞ்சுக்க முடியாது. அவ்வளவு மூல கிரந்த பிரமாணாதி புராணாதி கிரந்த ஸ்ருதி ஸ்மிருதி புராணானாம் ஆலயம்னு சொல்லக்கூடிய பகவத்பாதாளுடைய பரம்பரையில வந்தவாளான இந்த காமகோட்டி ஆச்சாரியால் அவ்வளவு கிரந்தங்களை பார்த்து அத்தனை விஷயங்களை திரட்டி கொடுத்துருக்கா. அந்த விஷயங்களை இன்னைக்கு நம்மளுக்கு சுலபமான முறையில குரோடீகரணம் பண்ணி பிரதி பங்கி உபன்யாசம் பண்ணி அனுகிரகம் பண்ணியிருக்கக்கூடிய நம்மளுடைய பரம ஸ்ரத்தா பாத்திர பூத்தாளான என்னுடைய பாக்கியமான என்னுடைய மீமாம்சா வேதாந்தாதி ஆச்சாரியாளா இருக்கக்கூடிய பிரம்மஸ்ரீ மகாமகோபாத்தியாய மணித்திரவிட சாஸ்திரிகள் இந்த கிட்டத்தட்ட ஒரு 1.5 வருஷமாக இந்த பக்தாள் ஸ்ரீமதி வித்யா ஜெயராமன் முதலிய ஆஸ்திகாளுடைய ஒரு பரிசிரமத்தினால தொடர்ந்து ஒவ்வொரு சுக்ல தசமி அப்படிங்கிறது அந்த ஆச்சாரியர்களுடைய ஒரு ஆராதனா திதியா இருக்கிறதுனால ஒரு 2 மாசத்துக்கு ஒருக்க அந்த மாதிரி ஒரு தொடர் முயற்சியாக ஆச்சாரிய நம்ம வித்யா குருமாரான ஸ்ரீ மனிதரோட சாஸ்திரிகளும் அதற்குண்டான அவகாசத்தை ஒதுக்கி கொடுத்து அதை தொடர்ந்து நமக்கு உபன்யாச மாலையா பண்ணி கொடுத்திருக்கா. நம்மளுடைய பிரார்த்தனை ஸ்ரீமடத்தின் சார்பிலையும் ஸ்ரீ காமகோட்டி பக்தாள் எல்லாருடைய சார்பிலையும் நான் ஸ்ரீ ஆச்சாரியர்களை பிரார்த்திச்சுக்க கூடியது. இது தொடர்ந்து இதே போல நம்மளுடைய பரமசிவேந்திராளா இருக்கட்டும் இன்னும் மேன்மேலும் நம்மளுடைய ஆச்சாரியாலாம் என்னென்ன கிரந்தங்கள்லாம் எழுதியிருக்க எவ்வளவு கிரந்தங்கள் எழுதியிருக்கா அது இன்னைக்கு அப்பிரசித்தமா இருந்துருக்கு. அதை இதே போல அவ அனுகிரகமாக எங்களுக்கு பண்ணி கொடுக்கணும் அப்படிங்கிறதா பிரார்த்திச்சுக்கிறேன். ஸ்ரீ மகாத்திரிபுர சுந்தரி சமேத சந்திரமௌலீஸ்வர சுவாமியும் அவளை நித்தியம் 3 வேளை ஆராதனம் பண்ணிட்டு இருக்கக்கூடியவான ஸ்ரீ காஞ்சிகாமகோடி பீட்டாதீஸ்வராலையும் நான் இங்கேயே இருந்து நான் ஸ்மரணம் பண்ணி பிரார்த்திச்சுக்கிறேன். எங்க வாத்தியாருக்கு தீர்காயுச ஆரோக்கியமாக இருந்து அவளும் மேன்மேலும் எங்களுக்கெல்லாம் சிஷ்யாளுக்கெல்லாம் அனுகிரகம் பண்ணிட்டு இருக்கும்படியான ஒரு அனுகிரகத்தை எங்க வாத்தியாருக்கு ஸ்ரீ மகாத்திரிபுர சுந்தரி சந்திரமௌலீஸ்வரரும் எங்க நம்ம பீட்டாதீஸ்வராலும் அனுகிரகம் பண்ணணுங்கிறதாக நான் பிரார்த்தனை பண்ணிக்கிறேன். இதோட நான் என்னுடைய கிருத்தஜதா வச்சனத்தை பூர்த்தி பண்ணிக்கிறேன். நமஸ்காரம்.